ओम बोली कल्पेश्वर महादेव की जय, बद्री विशाल धाम की जय, केदारनाथ धाम की जय, उत्तराखंड पावन धाम की जय, सत्य सनातन धर्म की जय। नमः पार्वती पतये, हर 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 महादेव शंभो। आज इस पतित पावन भूमि में कल्पेश्वर महादेव के श्री चरणों में, कामदेव रति मैया के श्री चरणों में विराजमान, और हमारा ये बड़ा सौभाग्य है कि यहाँ पर हमें बार बार भगवान का पूजन करने का अवसर मिलते रहता है। और आप लोग बड़े भाग्यशाली लोग हैं कि जो आपका यहाँ पे पूजन नित्य होता है, और बड़े सौभाग्यशाली आप लोग हैं। इस रति कुंड और भगवान कह सकते हैं आप कामदेव जी, और यहाँ पर भगवान रति जी शंकर की आराधना करती थी इस स्थान पर, और ये वही स्थान है। और ये यहाँ पे कल्पेश्वर महादेव हैं 500 मीटर की दूरी पर, और भगवान शंकर की यहाँ पे जटा की पूजा होती है भगवान कल्पेश्वर की। और यहाँ पे पंच केदार है, ये देवभूमि उत्तराखंड है। पंच केदार हैं, केदारनाथ जी हैं, मदमहेश्वर हैं, तुंगनाथ हैं, रुद्रनाथ हैं और कल्पनाथ हैं। तो यहाँ पे भगवान कल्पनाथ जी की जटाओं का पूजन होता है, और तुंगनाथ में भगवान की भुजाओं का पूजन होता है, और आप रुद्रनाथ में भगवान शंकर के मुख का पूजन होता है, मदमहेश्वर में भगवान की नाभि का पूजन होता है, और भगवान केदारनाथ में तो आप स्वयं यात्रा वहाँ पे करते हैं। भगवान वहाँ पे नंदी बैल और भगवान के पिंड के रूप में वहाँ पे पूजन किया जाता है। ये पंच केदार का महत्व ये केदार खंड में आता है। और यहाँ पर भगवान रति मैया भगवती रति जी ने यहाँ पर भगवान शंकर के लिए तपस्या की थी। और कहते हैं जब भगवान शंकर का जब ध्यान लीन में भगवान शंकर जी थे, तो उनके ध्यान को खंडित करने के लिए भगवान कामदेव और रति जी पहुँचे थे वहाँ पे। तो भगवान महादेव जी ने वहाँ पे कामदेव को भस्म किया था। और इस स्थान पे भी रति मैया आई, और ये रति गुफा है, यहाँ पे रति गुफा नाम से इसको जाना जाता है। और साक्षात रति ने यहाँ पे ही तप किया था। ये कामदेव जी की पत्नी है रति, और इन्होंने यहाँ पे तप किया था। ये देख सकते हैं आप कामदेव जी, और ये कुंड देख सकते हैं आप सामने पे रति कुंड है। तो यहाँ पर पूजन का इतना महत्व है, इतना फल है कि हम लोग सोच नहीं सकते हैं। और ये साक्षात केदार खंड के अंतर्गत ये आता है, और अलकनंदा के हम वाम दाहिने पार्श्व में हैं, भगवान कल्पेश्वर जी के श्री चरणों में हैं। और प्रथम प्रयाग भी यहाँ से ही निकलता है। अलकनंदा भगवान बद्री विशाल जी के श्री चरणों से आती है, भगवान बद्रीनाथ धाम से आती है। और आपकी जो धौली गंगा आती है वो तपोवन से आती है। तपोवन ये ऋषियों की भूमि है, तप करने वाली भूमि है तपोवन। और यहाँ से धौली गंगा प्रकट होती है, तब जाके धौली और अलकनंदा जब आपस में मिलती है तो भगवान विष्णु प्रयाग, यहाँ जोशीमठ से आप 12 किलोमीटर की दूरी पर विष्णु प्रयाग नामक स्थान पड़ता है, वहाँ पर अलकनंदा और धौली का संगम है। तत्पश्चात बद्री धाम की यात्रा होती है, और उसी के पूर्व हेलंग जगह नाम पड़ता है, वहाँ से आप दाहिने और आएंगे तो भगवान यहाँ पे रति और भगवान कामदेव जी का ये दिव्य सा मंदिर है। और ये गुफा है, यहाँ पे ये कुंड है, यहाँ गंगा नित्य प्रतिदिन 12 महीने यहाँ पे निकलती रहती है, और जो इसका पान करता है उसके सारे पाप नष्ट हो जाते हैं। ये आप देख सकते हैं कितना प्यारा सा सुंदर सा दृश्य है इस देवभूमि का, इस उत्तराखंड का। और हमारा तो बड़ा सौभाग्य है। और ये देवलोक ट्रस्ट काफ़ी अद्भुत ट्रस्ट है जो धार्मिक कार्य कराती रहती है, और ये सनातन को बढ़ाने का, एक हिंदुत्व को जागृत करने का एक कह सकते हैं आप बहुत बड़ा विख्यात ट्रस्ट है। ये हिंदुओं को जोड़ने का, सनातन को जोड़ने का ये बहुत बड़ा ट्रस्ट है, और इस ट्रस्ट को भी हम नमन करते हैं। और आपके द्वारा जितने भी लोग यजमान परिवार जुड़े हैं उनका नित्य यहाँ पे पूजन किया जाता है। तो आइए ज़्यादा समय ना लेते हुए और हम पूजन की तैयारी प्रारंभ करते हैं। यहाँ पे सर्वप्रथम गणेश जी का पूजन किया जाता है, तत्पश्चात भगवान वरुण कलश जी का पूजन किया जाता है, षोडश मातृका नवग्रह का पूजन किया जाता है, भगवान कामदेव का पूजन किया जाता है, भगवान शंकर महारुद्र जो देवाधिदेव हैं उनका रुद्राभिषेक यहाँ पे किया जाता है। तो आप लोग बड़े सौभाग्यशाली हैं और आइए आप पूजन को प्रारंभ करते हैं। स्मित पुंडरीकाक्षं शाबाह्यभ्यंतरस्वी भगवान पुंडरीकाक्षाय पुनादो, भगवान पुंडरीकाक्षाय पुनादो, भगवान पुंडरीकाक्षाय पुनादो। कमले नयन भगवान त्रिभुवन को पावन करी तिराचम्याच्युताय नमः, केशवाय नमः, माधवाय नमः स्वाहा, ऋषिकेशाय नमः, हस्तप्रक्षालनं महा। ओम पृथिवीति मंत्रस्य मेरुपृष्ठे सूत्रं सन्धा कुर्मो देवता कुर्माशनो प्रवेशनार्थे पृथिवी पूजने विनियोगः स्योना पृथिवी नो भुवनिक्षराणि विसनिच्छानः सर्वशप्रथाः पृथिव्ये नमः आधारशक्ते नमः शेषनागाय नमः कुर्माशनाय नमः अनन्ताशनाय नमः कमलासनाय नमः धरिणी नमः भूम्ये नमः। सर्वोपचारार्थे पाद्य अर्घ्य गन्धाक्षतं पत्रं पुष्पं समर्पयामि भ्यो नमो नमः। समुद्रवष्णे देवी पर्वतस्तनमण्डिते विष्णुपत्नी नमस्तुभ्यं भूमिदेवी नमोस्ते भूम्ये नमः। प्रार्थना प्रकट नमस्कारान् समर्पयामि। ओम अवसर्वन्तु ते भूता ये भूता भूमि संस्थिता ये भूता विघ्नकर्तारस्तेन श्रुति शिवाज्ञ अपक्रामन्त भूतानि पिशाचाः सर्वतो दिशं सर्वे साम्प्रबुधेन पूजा कर्म समारभेत। ओम प्राच्ये नमः अवाच्ये नमः उदिच्ये नमः ऐशान्ये नमः ऊर्ध्वाये नमः शेषभूम्ये नमः हस्तप्रक्षालनं महा। ओम भूर्भुवस्वः ततो भूमो गन्धन त्रिकोण षट्कोण मण्डलं विधाय तदुपरि त्रिपादिकं ताम्र अर्घपात्रं निधाय तत्र जलमध्याता गंगे चमने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधिं कुरु पुष्करा ध्यानितीर्थानि गंगाध्याः सरितस्तथा आयन्तु देव पूजार्थं दुरितक्षतकारका दशकलात्मने धर्मप्रदे वह्निमण्डलाय नमः द्वादशकलात्मने अर्पित सूर्यमण्डलाय नमः षोडशकलात्मने कामप्रद चन्द्रमण्डलाय नमः शंसत्वाय नमः रमृषे नमः तं तमसे नमः पं परमात्मने। ओम भूर्भुवस्वः गंगादि सरिभ्यो नमः प्रयागाय तीर्थेभ्यो नमः। सर्वोपचारार्थे पाद्यर्घ्यधाक्षतं पत्रं पुष्पं समर्पयामि भ्यो नमो नमः। ओम नमामि गंगे तव पादपङ्कजं सुरासुरे वन्दितदिव्यरूपं भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण सदा नराणां। गंगा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनयां चर्मावती वेदिका क्षिप्रा वेत्रवती महासुरनदी छाताया गण्डकी पूर्णा पूर्णजले समुद्रशयितां कुर्वन्तु नो मङ्गलम्। ओम भूर्भुवस्वः गंगादि सरिभ्यो नमः प्रयागादि तीर्थेभ्यो नमः। प्रार्थना प्रकट नमस्कारान् समर्पयामि। ओम भूर्भुवस्वः गन्धर्वदेवाय धूपात्राय नमः। धूरसि धूर्वधूर्वन्तं धूर्वतं जुष्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानाम शिवनितमगुं सस्नितमं पप्रितमं जुष्टतमं देवभूतं मा गन्धर्वदेवाय धूपात्राय नमः। सर्वोपचारार्थे पाद्य अर्घ्यगन्धाक्षतं पत्रं पुष्पं समर्पयामि भ्यो नमो नमः। ओम भूर्भुवस्वः घंटास्त गरुड़ाय नमः गरुड़वाहनाय नमो नमः। सर्वोपचारार्थे पाद्य अर्घ्य गन्धाक्षतं पत्रं पुष्पं समर्पयामि। आगमार्थं तु देवानां गमनार्थं तु रक्षसां सर्वभृत्तार्थाय घंटानादं करोम्यहं। भूर्भुवस्वः घंटास्त गरुड़ाय नमः गरुड़वाहनाय नमो नमः। ओम भूर्भुवस्वः दीपनाथ भैरवाय नमः। ओम चंद्रमा मनसो जातश्चक्षोः सूर्यो अजायता श्रोत्रां द्वायुष्य प्राणस्य मुखा दग्निराजायता दीपज्योति परम ज्योति दीपज्योति जनार्दनः दीपो हरतु मे पापं पूजा दीप नमोस्तु ते शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदा शत्रुबुद्धिविनाशाय दीपदेवो नमोस्तु ते दीपनाथ भैरवाय नमः। ध्यानार्थे पुष्पं समर्पयामि। सर्वोपचारार्थे पाद्य अर्घ्य गन्धाक्षतं पत्रं पुष्पं समर्पयामि भ्यो नमो नमः। ओम हरिः ओम महां धिया सदा त्रिमण्डलमध्यवर्ती नारायणः सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारे हिरण्यमय वपोधित शङ्खचक्राभुवन भास्कराय नमः। प्रत्यक्षदेव श्री सूर्यनारायणाय नमः। ध्यानार्थे पुष्पं समर्पयामि। पाद्योः पाद्यं समर्पयामि। हे सूर्यो सहस्रांशो तेजोराशि जगत्पते अनुकम्पयि मा भक्त्या गृहाणार्घ्यं दिवाकरः। हे सूर्यो सहस्रांशो तेजोराशि जगत्पते अनुकम्पयि मा भक्त्या गृहाणार्घ्यं दिवाकरः। हे सूर्यो सहस्रांशो तेजोराशि जगत्पते अनुकम्पयि मा भक्त्या गृहाणार्घ्यं दिवाकरः भुवन भास्कराय नमः। प्रत्यक्षदेव श्री सूर्यनारायणाय नमः। सर्वोपचारार्थे पाद्य अर्घ्यगन्धाक्षतं पत्रं पुष्पं समर्पयामि भ्यो नमो नमः। आदित्यं च नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मधात्रे नमो कर्मशाक्षिणे नमो प्रत्यक्षदेवाय भास्कराय नमो नमः। घृणि सूर्याय नमः भुवन भास्कराय नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। ओम हरिः ओम मा भूर्भुवः स्वः स्वस्ति स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातो। ॐ पयः पृथिव्यां पय ओषधीः पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः स्नप्रेस्थो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निदेवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः। शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि विश्वानि देव सवितद्दुरितानि पराशुवा जद्भद्रं तन्न आशुवा सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शशिपुरन्द्राभ्यां नमः। मातृपितृ कमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय शुभलाभसहिताय श्रीमन्महागणाधिपतये नमः। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजानना द्वादशेतानि नामानि अपठे शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटस्यैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शिष्यवल्लं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। अभीप्सितार्थसिद्ध्यर्थं पूजितो ह्यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति मंगलम येषां हृदयस्थो भगवान् मंगलाय तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते गृहं स्मरामि। लाभस्तिसां जयस्तिसां कुतस्तिसां पराजयः येषां इन्दीवृश्यामो हृदयस्थो जनार्दन यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरः तस्य विजयो भूति धुवानि त्रिमतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां। ॐ हरिः ॐ विष्णुर्विष्णुर्विष्णुः श्रीमन्मुकुन्द सचिदानन्दस्य परब्रह्मणो चिन्त्यानन्तशक्तेरिच्छाभिच्चरिते चतुर्दशलोकात्मके अण्टकटाहे स्वयमेव लीलयां स्वां सतस्तनमध्यवर्ती भगवतः श्रीनारायणस्य नाभिनालोद्भूतस्य सकललोकपितामहस्य ब्रह्मणो द्वितीयप्रार्धे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलयुगे कलिप्रथम चरणे भूर्लोके भारतवर्षे भरतखण्डे जम्बूद्वीपे आर्यावर्तान्तर्गत ब्रह्मावर्तेकदेशे ॐ भूर्भुवस्वः उत्तराखण्ड राज्यान्तर्गते केदारखण्डे केदारखण्डान्तर्गते चमोली जनपदे चमोली जनपदान्तर्गते बद्रिकाश्रमे सन्निकटेः अलकनन्दा धौली पावनतटेः माँ भगवती अखिलकोटि ब्रह्माण्ड नायिका माँ जगज्जननी राजराजेश्वरी चरणारविन्देषु भवानी शंकर महारुद्रदेवताः कल्पेश्वर महादेव चरणारविन्देषु कामदेवरती देव्याः चरणारविन्देषु कालनाम संवत्सरेः सूर्यदक्षिणायनेः मासानां मासोत्तमेः महामाङ्गल्यप्रदमासे कार्तिकमासे शुक्लपक्षे सप्तमी नाम्नीं शुभपुण्यतिथोऽयं शुक्रवासरेः उत्तराषाढानाम शुभनक्षत्रेः गण्डयोगेः वणिजकरणेः सूर्यतुलाराशिगतेः चन्द्रमकरराशिगतेः देवगुरुवृषराशिगतेः स्वस्वराशि स्थाने स्थितेषु सत्सु एवं ग्रहगुणगणविशेष विशिष्टायां शुभपुण्यतिथोः सप्तम्यां नाम्नीं शुभपुण्यतिथोऽयम् अध्यसमयेः मध्याह्नकालीन बेलायां मम यजमानस्य अलीमन गोत्रोत्पन्नः सुदीप्ता घोषजी कश्यप गोत्रोत्पन्नः अलकेश प्रताप सिंह जी वत्स गोत्रोत्पन्नः देवोलिना भट्टाचार्य जी वत्स गोत्रोत्पन्नः अयानपुरकायस्थ जी कश्यप गोत्रोत्पन्नः रोशन कुमार जी भरद्वाज गोत्रोत्पन्नः सुमित बर्थवाल जी नाग गोत्रोत्पन्नः अमित कुमार जी कश्यप गोत्रोत्पन्ना विनायक लोलेनावर जी भरद्वाज गोत्रोत्पन्ना मुकमला शिवशंकर जी भरद्वाज गोत्रोत्पन्ना मुकमला नागमणि जी हरिताश गोत्रोत्पन्ना प्रियंका मोहंती जी हरिताश गोत्रोत्पन्नः रजनीश रमन जी सेवा गोत्र उत्पन्नः अरुण जी गौतम गोत्रोत्पन्ना संदीप चौबे जी काश्यप गोत्रोत्पन्ना श्रद्धा दशंगले जी मरीचा महर्षि गोत्रोत्पन्ना नवीन कोलाटी जी मरीचा महर्षि गोत्रोत्पन्ना नवीन कोलाटी जी कश्यप गोत्रोत्पन्ना जीनल दिलीप विशरिया जी गर्ग गोत्रोत्पन्ना शिवम गर्ग जी कश्यप गोत्रोत्पन्ना सुभोजित प्यने जी कश्यप गोत्रोत्पन्ना श्रावाणी मंडोल जी भरद्वाज गोत्रोत्पन्ना सौरभ शर्मा जी हरितास गोत्रोत्पन्ना जयदीप रामकृष्ण महाजन जी डंगिरा गोत्रोत्पन्ना गौतमलाल पटेल जी गौंडर गोत्रोत्पन्ना विपिना कन्नन जी भरणी गोत्रोत्पन्ना कर्थिगा पांडे दिलीप जी गौतम ऋषि गोत्रोत्पन्ना रिया चौधरी जी गौतम ऋषि गोत्रोत्पन्ना अरित्रा सामंता जी अयना गुल्ला गोत्रोत्पन्ना अरुण कुमार पी जी कश्यप गोत्रोत्पन्ना प्रजक्ता राजेंद्र गोसावी जी कश्यप गोत्रोत्पन्ना विशाल रविंद्र पैठारकर जी कौशल गोत्रोत्पन्ना श्रीकांत बादल जी पेडीपाला गोत्रोत्पन्ना फणीधर कादुलूरी जी पैटिपाला गोत्रोत्पन्ना दुर्गा प्रशांति कादुलूरी जी गर्ग गोत्रोत्पन्ना आशीर्वाद राय जी सांडिल्य गोत्रोत्पन्ना अनिंध्य बनर्जी मंडिका गोत्रोत्पन्ना दीपक गुप्ता जी मंडिका गोत्रोत्पन्ना विनीत गुप्ता जी भरद्वाज गोत्रोत्पन्ना देवांजन देव जी भरद्वाज गोत्रोत्पन्ना अनुश्री मुखर्जी लाशा गोत्रोत्पन्ना सरिता लामा जी काशी गोत्रोत्पन्ना साई राय जी सुमति गोत्रोत्पन्ना मंजुला आनंद जी सुमति गोत्रोत्पन्ना नीतीश आनंद जी सुमति गोत्रोत्पन्ना निश्चय आनंद जी सुमति गोत्रोत्पन्ना निश्चय आनंद जी कश्यप गोत्रोत्पन्ना चंदन राय जी कश्यप गोत्रोत्पन्ना धवल ठाकुर जी हरिदास गोत्रोत्पन्ना ए सेवानी जी हरिदास गोत्रोत्पन्ना ए भानु प्रकाश रेड्डी जी कश्यप गोत्रोत्पन्ना श्रुति श्रीवास्तव जी कश्यप गोत्रोत्पन्ना सौरभ श्रीवास्तव जी बुधम काया गोत्रोत्पन्ना चित्रा कुमारी चैनेपल्ली जी गोयल गोत्रोत्पन्ना हर्षद गुप्ता जी कश्यप गोत्रोत्पन्ना चारू चावला जी अत्रि गोत्रोत्पन्ना अमरेंद्र कुमार जी कौशिक गोत्रोत्पन्ना गुरुदत्त राव जी महावरिया गोत्रोत्पन्ना रवि कुमार थान सिंह राजपूत जी अठवासिया गोत्रोत्पन्ना सैफाली शर्मा जी कौशिक गोत्रोत्पन्ना शुभम कौशिक जी कश्यप गोत्रोत्पन्ना मोहनीश श्रीवास्तव जी कानव गोत्रोत्पन्ना लीना शर्मा जी कानव गोत्रोत्पन्ना राजीव शर्मा जी कानव गोत्रोत्पन्ना गौरी शर्मा जी कानव गोत्रोत्पन्ना कार्तिकायन शर्मा जी शिव गोत्रोत्पन्ना यासिक जी कश्यप गोत्रोत्पन्ना पुष्कर मिश्रा जी पौनाश गोत्रोत्पन्ना नीरव हरीश कुमार दवे जी शिवा गोत्रोत्पन्ना निखिल बी जी देवल आचार्य गोत्रोत्पन्ना वरुण राजे जी देवल आचार्य गोत्रोत्पन्ना चित्रा वरुण राजे जी भरद्वाज गोत्रोत्पन्ना आर्यम त्यागी जी हरितास गोत्रोत्पन्ना टी श्रीनिवास शशांक जी हरितास गोत्रोत्पन्ना टी अखिल कुमार जी नायर गोत्रोत्पन्ना अंजलि are जी गर्ग गोत्रोत्पन्ना दिव्यांश गर्ग जी ब्राह्मण गोत्रोत्पन्ना पल्लवी मिश्रा जी निमेश गोत्रोत्पन्ना गरिमा सिंह जी कौशिक गोत्रोत्पन्ना अंशु शर्मा जी गोयल गोत्रोत्पन्ना मानक गुप्ता जी कश्यप गोत्रोत्पन्ना तबस्सुम शेख जी कश्यप गोत्रोत्पन्ना दिव्या नाबरियार जी वैशिष्ट गोत्रोत्पन्ना नेहा शर्मा जी सांडिल्य गोत्रोत्पन्ना रामेश्वर सुदान जी सांडिल्य गोत्रोत्पन्ना शैलेश पटेल जी सांडिल्य गोत्रोत्पन्ना हिरल पटेल जी गर्ग गोत्रोत्पन्ना जश्मी जैन जी अनवरिया पंगोरिया गोत्रोत्पन्ना प्रशांत गुप्ता जी कश्यप गोत्रोत्पन्ना देवाशीष दास जी भारतवाजम गोत्रोत्पन्ना उत्थरा श्रीधरन जी शिवा गोत्रोत्पन्ना प्रभु शंकर जी कश्यप गोत्रोत्पन्ना रति गुप्ता जी कश्यप गोत्रोत्पन्ना वैभव गुप्ता जी कश्यप गोत्रोत्पन्ना रोहित दीपक मध्यान जी कश्यप गोत्रोत्पन्ना संगीत जी दक्ष ऋषि गोत्रोत्पन्ना रामकृष्ण जी दक्ष ऋषि गोत्रोत्पन्ना दीप्ति जी कश्यप गोत्रोत्पन्ना देवाशीष मंडल जी मम यजमानस्य सपरिवारस्य सकुटुम्बस्य मेषादिमीन पर्यन्तं श्रुति स्मृति पुराणोक्त पुण्यफल प्राप्त्यर्थम अस्माकं सर्वेषां सकुटुम्बानां क्षेमस्थित्यायुरारोग्यैश्वर्याभिवृद्ध्यर्थं त्रिविधतापोपशमनार्थं लाभार्थं क्षेमार्थं विजयार्थं मनकामना सिद्ध्यर्थं लक्ष्मी परिहारपूर्वक दशविध लक्ष्मी फलप्राप्त्यर्थम् अस्माकं सर्वेषां समस्त दोषोपशान्त्यर्थं यहामुत्र सकल भोगादि चतुर्विध पुरुषार्थ सिद्ध्यर्थं कायिक वाचिक मानसिक सांसर्गिकादि पापानां क्षयार्थं आध्यात्मिक आदिदैविक आदि भौतिक त्रिविध तापोपशांति सकल दुख शेष निवृत्ति पूर्वक नित्य कल्याण प्राप्त्यर्थं यजमानस्य जन्म कुंडल्यां वर्ष कुंडल्यां गोचर कुंडल्यां दशा विंशोत्तरी कृत सर्व कुयोग निवारणार्थं वा जन्म राशे सकाशाध्ये केचिद् विरुद्ध चतुर्थाष्टम द्वादश स्थान स्थित क्रूर ग्रहास्तेः सूचितं सूचयिष्यमाणं च यत् सर्वारिष्ट तद्विनाश द्वारा नवम एकादश स्थान स्थित वंशुभ फल प्राप्त्यर्थम् अस्मिन् आदित्यादि नवग्रहानुकूलता सिद्ध्यर्थं च श्री भवानी शंकर देवताः चरणारविन्देषु कामदेवरति चरणारविन्देषु भक्ति प्रीति कामना हेतवे मम यजमानस्याः सफल कामना हेतवे अद्य दिवसे मध्याह्नकालीन वेलायां गणेशाम्बिकाः पूजनान्तर्गत वरुणकलश देवताः पूजनान्तर्गत सूर्यादि नवग्रहमण्डल देवताः पूजनान्तर्गत षोडशमातृकाः पूजनान्तर्गतः कामदेव पूजनान्तर्गतः रतिमय्याः पूजनान्तर्गतेः महारुद्र भवानी शंकर देवता लिंगोपरि यथोपचारेः यथोमिलितोपचारेः पंचोपचारेः षोडशोपचारेः भवानी रुद्रशंकर देवताः पूजनं महाभिषेकम् अहं करिष्ये वयं करिष्यामहे। जज्जाग्रतो दूरमुदेति देवन्तदुसुप्तस्य तथैवेति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु संकल्प सिद्धिरस्तु। ओम हरिः ओम महा विष्णु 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 श्रीमद्भगवतो महापुरुषस्य विष्णुराधनया प्रवर्तमानस्य अद्य श्री ब्रह्मणोनि द्वितीय प्रार्थे श्री श्वेतवाराहकल्पे जम्बूद्वीपे भारतवर्षे भरतखंडे आर्यावर्तांतर्गत उत्तराखंड प्रदेशांतर्गते गढ़वाल मंडले चमोली जनपदे चमोली जनपदांतर्गते केदारखंडे केदारखंडांतर्गते बद्रिकाश्रमे अलकनंदा पावनतटे भगवान कल्पेश्वर महादेव चरणारविंदेषु कालयुक्त नाम संवत्सरे मासानां मासोत्तमे कार्तिकमासे शुक्लपक्षे सप्तमी नाम्नीं शुभपुण्यतिथ्यां शुक्रवासरे उत्तराषाढा नाम शुभ नक्षत्रे गण्डयोगे वणिष्करणे सूर्यतुला राशिगते चंद्रमकर राशिगते देवगुरु वृष राशिगते स्वस्व राशि स्थान स्थितेषु सत्सु एवं ग्रह गुण विशेष विशिष्टायां शुभ पुण्यतिथोः वत्स गोत्रोत्पन्नः देवोलिना भट्टाचार्य जी भरद्वाज गोत्रोत्पन्नः सुमित बर्धवाल जी भरद्वाज गोत्रोत्पन्नः मुकमला शिवशंकर जी कश्यप गोत्रोत्पन्नः शुभोजित प्यने जी गौतम ऋषि गोत्रोत्पन्ना रिया चौधरी जी अयना गुल्ला गोत्रोत्पन्ना अरुण कुमार पी जी कौशल गोत्रोत्पन्ना श्रीकांत बादल जी बुदमकाया गोत्रोत्पन्ना चिन्ना कुमारी चिन्नीपल्ली जी गोयल गोत्रोत्पन्ना हर्षित गुप्ता जी अत्रि गोत्रोत्पन्ना अमरेंद्र कुमार जी गर्ग गोत्रोत्पन्ना दिव्यांश गर्ग जी कौशिक गोत्रोत्पन्ना अंशु शर्मा जी यजमानस्य सपरिवारस्य सकुटुम्बस्य मेषादिमेन पर्यन्तं श्रुति स्मृति पुराणोक्त पुण्यफल प्राप्त्यर्थम अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्मी चिरकाल संरक्षण हेतवे मम यजमानस्य सकुटुम्बानाम् अद्य दिवसे मध्याह्नकालीन बेलायां भगवान कामदेव चरणारविंदेषु रतिमय्या चरणारविंदेषु भगवान कल्पेश्वर महादेव चरणारविंदेषु अद्य समये भवानी शंकर देवताः भवानी शंकर देवताः पूजनान्तर्गत अद्य समये वस्त्र भोग समस्त श्रृंगार पूजनं तथा च कामदेव पूजनं रतिपूजनम् अहं करिष्ये। गणपति प्रजापति ऋषि यजु छंदो गणपति देवता गणपत्या आवाहने पूजने विनियोगः। ओम गजाननं भूतगणादिसेवितं कपित्थजम्बो फलचार भक्षणम् उमासुतं शोक विनाशकारकं नमामि विघ्नेश्वरपादपद्मं गणेशामिकाभ्यां नमः। पुष्पा ध्यानार्थे पुष्पं समर्पयामि। पुष्पासनं मा ओम भूर्भुवस्व गणेशाम्बिकाभ्यां नमः। पुष्पासनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोर् समर्पयामि। मुखे आचमनीयजलं समर्पयामि। सर्वाङ्गस्नानीयजलं समर्पयामि। सर्वे मिलित्वा पंचामृत स्नानं मा ओम पंचनद्याः सरस्वतीमपियन्ति स्त्रोतशः सरस्वती तु पंचदासो देशे भवत्सरिता। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते शुद्ध आचमनीय जलं समर्पयामि। वस्त्रोपवस्त्रं मा जुवा श्वासाः परवीत आगस स्त्रियान् भवति जायमानः तन्धीरा स कवय उन्यन्ति स्वाध्यो मनसा देवयन्तः। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रोपवस्त्रान्ते आचमनीय जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतिरसजं पुरसात् आयुष्यमग्रपतिमुञ्चस्तुभ्यं यज्ञोपवीतं बलमस्तु दिजा यज्ञोपवीतं समर्पयामि। त्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वां मुखदि स्वामो राजा विद्वान् क्ष्मादमुचिता। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। गन्धं समर्पयामि। अक्षतं समर्पयामि। पत्रं पुष्पं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि व प्रभो मया युतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। गणेशाम्बिकाभ्यां नमः। पुष्पमालां समर्पयामि। धूपम् आघ्रापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनं मा नैवेद्यं नाव्या आसीदन्तरिक्षं शिष्णो द्यौः श्यामवर्ततामद्भ्यां भूमिदिशः स्रोतान् तथा लोकान् अकल्पयन्ना। ओम भूर्भुवस्वः नैवेद्यं निवेदयामि। नाव्या आसीदन्तरिक्षं शिष्णो द्यौः श्यामवर्ततामद्भ्यां भूमिदिशः स्रोतान् तथा लोकान् अकल्पयन्ना। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। नैवेद्यं निवेदयामि। ओम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा उदानाय स्वाहा। मध्ये मध्ये आचमनीय जलं समर्पयामि। उत्तरापोषणं समर्पयामि। मुख प्रक्षालनं समर्पयामि। आचमनीय जलं समर्पयामि। मुखवासार्थे पुङ्गीफल ताम्बूलम्। ओम मुखे ते ताम्बूलं नयनयुगले कज्जलकला ललाटे काश्मीरं विलसति गले मौक्तिकलिता स्फुरत्काञ्ची साटे पृथुकटितटे हाटकमयी भजामि त्वां गौरीं नगपति किशोरीमविरता। मुखवासार्थे पुङ्गीफल ताम्बूलं समर्पयामि। षाड्गुणार्थे द्रव्यदीक्षां समर्पयामि। नीराजनं समर्पयामि। ॐ भूर्भुवस्वः विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय शुकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशनपराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तप्रसन्नवरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमस्ते रुद्ररूपाय करिरूपाय ते नमः विश्वरूप स्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायक। त्वां विघ्नशत्रुर्दलनेते सुन्दरेते भक्तप्रेते सुखदेते फलप्रदेते विद्याप्रदेते गहरेते सुन्दितेभ्यो गणेश्वरदो भव नित्यमेव गणेश पूजने कर्म यन्यूनामत्कं कितं तेन सर्वेण सर्वात्मा प्रसन्नोऽस्तु सदा। मम गणेशाम्बिकाभ्य नमः प्रार्थना नमस्कारान् समर्पयामि। अनेन कृतेन पूजनेन गणेशाम्बिकाः प्रियतां नमः। आय नमो नमः। ओम कलशस्य मुखे विष्णुकण्ठे रुद्रसमासिता मूले त्वस्यस्तो ब्रह्मा मध्ये मातृगणास्मिताः कुक्षो तो सागरा सर्वे सप्तद्वीपा वसुंधरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणा अंगे सहिता सर्वे कलशं तो समासिताः। अत्र गायत्री सावित्री शान्ति पुष्टिकरी तथा आयन्दुदेव पूजार्थं दुरितक्षतकारका पाम्पते वरुणाय नमः। वरुणकलशाय नमः। पादयोः पाद्यं समर्पयामि, हस्तयोर् समर्पयामि, मुखे आचमनीयजलं समर्पयामि, सर्वाङ्गस्नानीयजलं समर्पयामि। सर्वे मिलित्वा पञ्चामृत स्नानं पञ्चनद्याः सरस्वतीं अप्यन्ति स्त्रोतसः सरस्वती तो पञ्चदासो दिशे भवत्सरिता अपाम्पते वरुणाय नमः। वरुणकलशाय नमः। पञ्चामृत स्नानं समर्पयामि। पञ्चामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते शुद्ध आचमनीय जलं समर्पयामि। वस्त्रोपवस्त्रं मा जुवा सुवासाः परिवेत् आगसुस्त्रेयन् भवति जायमानः तन्धीरा स कव्य उन्यन्ति स्वाध्यो मनसा देवयन्ता। ओं भुर्वस्वापाम्पते वरुणाय नमः। वरुणकलशाय नमः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रोपवस्त्रान्ते आचमनीय जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सहजं पुरसात् आयुष्यमग्रमतिमुञ्च स्वरूपं यज्ञोपवीतं बलमस्तु तेज यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीय जलं समर्पयामि। गन्धं मा ओं त्वां गन्धर्वा खनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामुखदि स्वामो राजा विद्वान् क्षमादमुजदा अपाम्पदे वरुणाय नमः। वरुणकलशाय नमो नमः। गन्धं समर्पयामि। गन्धं समर्पयामि ते अक्षतं समर्पयामि, पत्रं पुष्पं समर्पयामि, धूपम् आघ्रापयामि, प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनं मा सर्वविधनैवेद्यं नाव्या आशीदन्तरिक्षं शिष्णो द्यौः समवर्ततामद्भ्यां भूमिदिशः श्रोत्रान् तथा लोकान् अकल्पयन्ना। ओं भुरस्वापाम्पते वरुणाय नमः। वरुणकलशाय नमः। नैवेद्यं निवेदयामि। ओं प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा। मध्ये मध्ये आचमनीयजलं समर्पयामि, उत्तरापोषणं समर्पयामि, मुखप्रक्षालनं समर्पयामि, आचमनीयजलं समर्पयामि, मुखवासार्थे पुङ्गिफलताम्बूलं समर्पयामि, षड्गुणार्थे द्विभक्षां समर्पयामि, कर्पूरनीराजनं समर्पयामि। हस्तप्रक्षालनं मा प्रार्थयेतः। ओम देवदानव संवादे मध्यमानि महोदधो उत्पन्नोऽसि तदा कुम्भः विधृतो विष्णुना स्वयं त्वत्वयि सर्वतीर्थानि देवा सर्वे त्वयि स्था त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठिता शिवस्त्वं त्वमेवास्य विष्णुस्त्वं च प्रजापति आदित्यावशो रुद्रा विश्वदेवा स्वपैतृका। ॐ नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपासहस्ताय शासनाय जलादिनाथाय नमो नमस्ते पाशुपाणि नमस्तुभ्यं पद्मिनी जीवनायका। यावत् पूजां करिष्यामि तावत् त्वं सन्निधो भव। पाम्पते वरुणाय नमः। वरुणकलशाय नमो नमः। प्रार्थनापूर्वकं नमस्कारं समर्पयामि। अनेन कृतेन पूजनेन अपाम्पते वरुणाय प्रियतां नमः। बलि वरुणकलश भगवान की जय हो। अग्रे हे षोडशमातृकायै नमः। गौरी पद्माश्री मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मात्रो लोकमात्रा धिते पुष्टे धातुष्टे आत्मना कुलदेवता गणेशनादिका हेतु विर्ज्यो पूजास्तु षोडशा षोडशमातृकायै नमः। ध्यानार्थे पुष्पं समर्पयामि, सर्वोपचारार्थे पाद्रगन्धाक्षतं पत्रं पुष्पं समर्पयामि। भ्यो नमो नमः। सूर्यादि नव ग्रहमण्डल देवताभ्यो नमो नमः। ब्रह्मा मुरारिस्य पुरान्तकारी भानु शशि भूमिस्थो बुधस्य गुरुश्च शुक्रासनराव केतवा सर्वे ग्रह शान्तिकरा भवन्तु। ओं भूरस्व सूर्यादि नव ग्रहमण्डल देवताभ्यो नमो नमः। ध्यानार्थे पुष्पं समर्पयामि। ॐ जपाकुसुम शङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतुसाराभं क्षीरोदारणं सम्भवं नमामि ससिनं सोमं शम्भुर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिशमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यमं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं च लोकेशं तं नमामि बृहस्पतिं हिमकुण्डमिलालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जन समाभासं रविपुत्रं छायामार्तन शम्भूतं तं नमामि शनिशनं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं शृङ्गिका गर्भशम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं सूर्यादि नवग्रहमण्डलदेवताभ्यो नमो नमः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। हस्ते जलमादाय अनेन कृतेन पूजनेन सूर्यादि नवग्रहमण्डलदेवताः प्रियतां नमः। अग्रे हे भवानीशङ्कर देवताभ्यो नमः। कामदेवाय नमः। हस्ते पुष्पाण्यादाय ॐ भूर्भुवस्व भवानीशङ्कर देवताभ्यो नमः। कामदेवाय नमः। ॐ असितिगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वे लिखति यदि गृहीत्वा शारदा सर्वकालं। तदपि तव गुणानामीश पारं नयाति। ध्यायि नित्यं महीसं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पदमाशीनं समन्तास्तुतममर्गणैर्व्याघ्रकृतिं वशानं विश्वाध्यं विश्वबन्ध्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतच्छमस्व। जय जय करुणाब्धि श्री महादेव शंभो। ओम भूरश्वा भवानी शंकर रुद्र देवताभ्यो नमः। कामदेवाय नमः। ध्यानार्थे पुष्पं समर्पयामि। ओम हरि ओम महाभवानी शंकर देवताभ्यो नमो नमः। पादयोः पाद्यं समर्पयामि, हस्तयोरर्घ्यं समर्पयामि, मुखे आचमनीय जलं समर्पयामि, सर्वांग स्नानीय जलं समर्पयामि। ओम महाभिषेकं महा। ओम हरि ओम महाभूर्भुवस्व भवानी शंकर देवताभ्यो नमो नमः। ओम पयः पृथिव्यां पय ओगदीको पयो दिव्यन्तरिक्षे पयोधाः पयश्रुतिः प्रदिशा सन्तु मह्यं मा। ओम भूर्भुवस्वः भवानी शंकर देवताभ्यो नमो नमः। पयस्नानं समर्पयामि, पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धोदकस्नानान्ते शुद्ध आचमनीयजलं समर्पयामि। सर्वे मिलित्वा पञ्चामृतस्नानं मा पञ्चनद्याः सरस्वतीमपि स्त्रोतसः सरस्वती तु पञ्चदासो देशे भवत्सहिता। ओम भूर्भुवस्वः भवानी शंकर देवताभ्यो नमो नमः। पंचामृत स्नानं समर्पयामि, पंचामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि, शुद्धोदक स्नानान्ते शुद्ध आचमनीय जलं समर्पयामि। महा ओम हरि ओम मा। ओम नमस्ते रुद्रमन्योतैखवे नमः। भाव्यामृते नमः। जातिरुद्रशिवातनो रघोरा पापकासनीतयान सन्वासन्तमया गिरिछन्दाभिजागसेः जामिकुङ्गिरे सन्तहस्ते विभर्खिस्तवे शिवाङ्गिरितृताङ्गुरमाहि घोषेः पुरखञ्जगदाशिवेन वशात्वागिरिसाच्छावदामस्य च धानः सर्वमि जगदक्ष्मगुंशमना असता अध्यवोचदधिवक्ता प्रथमो देव्यभिकका अहिश्च सर्वाञ्जं भिन् सर्वांश्च जातु धान्योधराचैः परासुवा असोजस्ताम्रो अरुणा उत बभ्रोः सुमङ्गलाः जयचेन गुणरुद्रा अपितो दिक्षुस्ताः सहस्रशो वैखा हेड ए महि असोजो सर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्यन्नदिष्णन्नुदः जः सदिष्टोमिर्यादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सितवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्मनस्त्वमुभयोरात्यो जामा जास्यते हस्तैखवः पराता भगो वपा विजन्धनुः कपर्दिनो विशल्यो बाणवा उता अनेसन्यसिजा इखव आभुरशनिखङ्गदिः जाते हेतिर्मि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमक्ष्मया परिभुजा परिते धन्वनो हेतिरिष्मान् विनक्तो विश्वतः अथो कुदिस्तवारे अस्मिन् देहितं मा अवतत्य धनुष्ट्वा गुं सहस्राक्षिशते घुदे निशिजशल्यानां मुखासि वो नः शमना भवा नमस्त आयुधाया नादतायिष्णवाभ्यामुदते नमो भाव्यं तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मा मानवदेहि पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखाः मानस्तोकतने मानो आयुखु मानो गोखु मानो अश्वेखुरीरिखा मानो वीरान्द्रभामिनो वधीदिहा विखमन्तः सदमित्वा हवामहे नमो हिरण्य सर्वतस्मित्वात्यादिशृशाङ्गुलं पुरुष एवेदगुं सर्वञ्चित भूतं च भाव्यं मा उतामृततुस्ते सानो जननेनातिरोहते तामानुषमिहि मातो जायाश्च पुरुषा पादुष्यंश भूतानि त्रिपादुष्यामृतं दिवे त्रिपादूर्ध्वौ तत्पुरुषा पादुष्यः भवत् पुनः ततो विक्रम विक्रामत्सासुनानश्ने अभिततो विराट जायत विराजो अधिपुरुषः स जातो अतिरिच्य पश्चात् भूमिमतो पुरः तस्मात् ज्ञात् सर्वभूताः संभृतं पृथदाज्यं पशुंस्तासक्रे वायव्यानारण्य ग्राम्याश्च जे तस्मात् ज्ञात् सर्वभूत ऋषः सामान्य जगिरे छन्दागुंसि जगिरे तस्माद्याजुस्माद् जायत तस्मात् श्वा अजायन्त चेके चोभयाददाः गावो हजगिरे तस्मात् तस्मात् जाता जावयः तं जज्ञं बर्हिः प्रोक्षन् पुरुषं जातमकृतः तैनु दैवायजं तस्साध्यारिखायस्य चेजत् पुरुषं व्यधोकैधाव्यकल्पेन मुखं किमशासकीं बाहु किमोरोपादावशिते ब्राह्मणस्य मुखमाशित बाहुराजन्यः कृतः उरुतदस्य दिवस्य प्रतिबाङ्गुशोद्रो अजायत चन्द्रमा मनसो जातचक्षोः सोजो अजायत श्रुतं द्वैष प्राणस्य मुखादग्निरजायत नाभ्य आसीदन्तरिक्षं शिष्णो द्यौः समवर्ततां ध्यं भूमिदिशः स्रोतां तथा लोकान् अकल्पेन चित्तपुरुषेण हविखा देवा जिज्ञमतन्वतावसन्तोषास्यदाजं ग्रीक् मेद्मः शरद्धविः सप्तास्यासन् पैधयस्त्रिः सप्तशमिदाः कृताः देवा जतिकिन्तन्वाना अबध्नन् पुरुषं पशुम्मा जज्ञेन जज्ञमय जनता देवास्तानि धर्माणि प्रथमान्यासन्नाते अनाकं महिमानः सछन्द चित्रा पूर्वेशाद्याः सन्ति देवाः। ओम हरिः ओम मा आशोहोसि सानो बृखभो न भीमो घना घनः छवणस्य रिखणी नामा संक्रन्दनो निमिख एकवीरगुंशदा गुंशयना अजयत्सा कमिन्द्राः संक्रन्दनेन निमिखेन जिष्णुना जुत्कारेण दुष्यवनेन दिशुना तदिन्द्रेण जयत तत्सह द्वं जुदो नर इखो हस्तेन विष्णुः सगिखो हस्ते सनिखङ्गिभिः सर्गि सगुंशिष्टा सयुधा इन्द्रो गणेनः। ॐ हरिः ॐ मा शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः सीतः सीताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभोरूपाः पार्जन्याः। ॐ भूर्वस्वः भवानी शङ्कर रुद्रदेवताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि। वस्त्रोपवस्त्रं मा ॐ जुवा सुवासाः परवीत आगस उस्त्रेयान् भवति जायमानः तन्धीरा स कवय उन्यन्ति स्वाध्यो मनसा देवयन्तः। ॐ जुवा सुवासाः परवीत आगस उस्त्रेयान् भवति जायमानः तन्धीरा स कवय उन्यन्ति स्वाध्यो मनसा देवयन्तः। ॐ भूर्भुवस्सुवः भवानी शङ्कर देवताभ्यो नमः। वस्त्रोपवस्त्रं मा वस्त्रोपवस्त्रं समर्पयामि। ॐ हरिः ॐ महा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमेव बन्धनान् मृत्युर्मुक्षीयमामृतात् त्वां गन्धर्वा अखन्नस्त्वाम् इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् क्षमादमुच्यता। ॐ त्वां गन्धर्वा अखनस्त्वाम् इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् क्षमादमुच्यता। गन्धद्वारा दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वगन्धानां तामिहोपहुरे श्रियम्। ॐ भवानी शङ्करदेवताभ्यो नमो नमः। गन्धं समर्पयामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमे बन्धनान् मृत्युर्मुक्षीयमामृतातः। गन्धं समर्पयामि। अक्षतं समर्पयामि। पत्रं पुष्पं महा ॐ ओखदेः प्रतिमोदध्वं पुष्पवतेः प्रशोवरेः अश्वा इव सचित्वरिर्विरुधः पारैष्णवः। ॐ भूर्भुवस्सुवः भवानी शङ्करदेवताभ्यो नमः। पुष्पं समर्पयामि। धूपम् आघ्रापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनं महा अथ नैवेद्यम्। ॐ नाव्या आशेदन्तरिक्षं शेष्णोद्यौः समवर्ततामद्भ्यां भूमिदिशः स्रोत्रान् तथा लोकान् अकल्पयन्ना अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरा बान्धवा शिवभक्तस्य सुदेशो भुवनत्रयं मा। ॐ भूर्भुवस्सुवः भवानी शङ्करदेवताभ्यो नमः। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा समानाय स्वाहा उदानाय स्वाहा। मध्ये मध्ये आचमनीयजलं समर्पयामि। उत्तरापोषणं समर्पयामि। मुखप्रक्षालनं समर्पयामि। आचमनीयजलं समर्पयामि। मुखवासार्थे पुङ्गे फलताम्बूलं समर्पयामि। करोद्वर्तनार्थे गन्धं समर्पयामि। सार्गुण्यार्थे द्रव्यदक्षिणां समर्पयामि। नीराजनं समर्पयामि। हस्तप्रक्षालनं महा प्रार्थयेतः कण्ठे यस्य लसत्करालगरलं गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दिस्कन्दगणाधिराजसहिता श्री विश्वनाथ प्रभो काशी मन्दिर संस्थितोऽखिलगुरोर्देयात् सदा मङ्गलम्। ॐ भूर्भुवस्सुवः भवानी शङ्करदेवताभ्यो नमो नमः। प्रार्थना प्रकट नमस्कारान् समर्पयामि। हस्ते जलमादाय अनेन कृतेन पूजनेन भवानी शंकर रुद्रदेवताः प्रियतां नमः। बोले शंकर भगवान की जय। ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य जवस्य पद्भागं शूद्रो अजायत स्वाहा। ॐ भूर्भुवस्सुवः ॐ सूर्याय नमः स्वाहा। ॐ चन्द्रमसे नमः स्वाहा। ॐ भौमाय नमः स्वाहा। ॐ बुधाय नमः स्वाहा। ॐ बृहस्पतये नमः स्वाहा। ॐ शुक्राय नमः स्वाहा। ॐ शनिश्चराय नमः स्वाहा। ॐ राहुवे नमः स्वाहा। ॐ केतवे नमः स्वाहा। श्रीमन्महागणाधिपतये नमः स्वाहा। लक्ष्मीनारायणाभ्यः नमः स्वाहा। उमामहेश्वराभ्यः नमः स्वाहा। वाणी हिरण्यगर्भाभ्यः नमः स्वाहा। शशिपुरन्द्राभ्यः नमः स्वाहा। मातृपितृ कमलेभ्यो नमः स्वाहा। इष्टदेवताभ्यो नमः स्वाहा। कुलदेवताभ्यो नमः स्वाहा। ग्रामदेवताभ्यो नमः स्वाहा। स्थानदेवताभ्यो नमः स्वाहा। वास्तुदेवताभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। सर्वेभ्यो ब्राह्मणेभ्यो नमः स्वाहा। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः स्वाहा। ॐ हरिः ॐ महापूर्णा दर्विपरापत सुपूर्णा पुनरापतावस्नैव विक्रीणा वह इखमूर्जगुं शतक्रदो पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा। हरि ओम गणानां गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहम जानि गर्भधं मा त्वमजासि गर्भधं मा। ॐ वृषगं गणपतये नमः स्वाहा। ॐ अम्बे अम्बिके अम्बालिके नमा नैति कश्चन सत्यश्वकाः सुभद्रिकां काम्पीलवासिनीं मा। ॐ अम्बिकायै नमः स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद् श्रीमतः सुरोचोवेन आवाह सबज्ञोपमास्य विष्टाः सजस्य तस्य विवाह। ओम ब्रह्मणे नमः स्वाहा। ओम नमस्ते रुद्रमन्योदुतैखवे नमः बाहुभ्यामृते नमः जातिरुद्रशिवा तनूरघोरा पापकाशिनी तया नसन्वासन्तं या गिरिशन्ता विचाकशीः स्वाहा। ओम त्रातारमिन्द्रममितारमिन्द्रगुं हवि हविषु हवगुं सुरमिन्द्रम भयामि शुक्रं पुरहोतगुं स्वस्ति नो मघवाधात्विन्द्रः। ओम भूर्भुवस्वः इन्द्राय नमः स्वाहा। ओम सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रपाद शभूमिगुं सर्वत्यस्पित्वा त्यतिष्ठदशाङ्गुलं मा स्वाहा। पुरुष एवेदगुं सर्वञ्जतभूतं च भाव्यं मा उत्तामृतत्वस्य सानुजधन्येनातिरोहति स्वाहा। एतावानस्य महिमातो जायस्य पुरुषा पादुष्य विश्वभूतानि त्रिपादस्यामृतं देवी स्वाहा। त्रिपादूर्ध्वदत्पुरुषा पाद हरि ओम गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो मम आहम जानि गर्भधं त्वमजासि गर्भधं मा। ओम वृषागं गणपते नमः स्वाहा। ओम अम्बे अम्बिके अम्बालिके नमा नैति कश्चन ससत्यश्वकाः सुभद्रिकां काम्पीलवासिनीं मा। ओम अम्बिकायै नमः स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद् श्रीमतः सुरोचोवेन आवाह सबज्ञोपमास्य विष्टाः सजस्य जौनिमस्य तस्य विवाह। ओम ब्रह्मणे नमः स्वाहा। ओम नमस्ते रुद्रमन्योदुतैखवे नमः बाहुभ्यामृते नमः जातिरुद्रशिवा तनूरघोरा पापकाशिनी तया नसन्वासन्तं या गिरिशन्ता विचाकशीः स्वाहा। ओम त्रातारमिन्द्रममितारमिन्द्रगुं हवि हविषु हवगुं सुरमिन्द्रम भयामि शुक्रं पुरहोतगुं स्वस्ति नो मघवाधात्विन्द्रः। ओम भूर्भुवस्वः इन्द्राय नमः स्वाहा। ओम सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रपाद शभूमिगुं सर्वत्यस्पित्वा त्यतिष्ठदशाङ्गुलं मा स्वाहा। पुरुष एवेदगुं सर्वञ्जतभूतं च भाव्यं मा उत्तामृतत्वस्य सानुजधन्येनातिरोहति स्वाहा। एतावानस्य महिमातो जायस्य पुरुषा पादुष्य विश्वभूतानि त्रिपादस्यामृतं देवी स्वाहा। त्रिपादूर्ध्वदत्पुरुषा हरि ओम गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो मम आहम जानि गर्भधं त्वमजासि गर्भधं मा। ओम वृषागं गणपते नमः स्वाहा। ओम अम्बे अम्बिके अम्बालिके नमा नैति कश्चन ससत्यश्वकाः सुभद्रिकां काम्पीलवासिनीं मा। ओम अम्बिकायै नमः स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद् श्रीमतः सुरोचोवेन आवाह सबज्ञोपमास्य विष्टाः सजस्य जौनिमस्य तस्य विवाह। ओम ब्रह्मणे नमः स्वाहा। ओम नमस्ते रुद्रमन्योदुतैखवे नमः बाहुभ्यामृते नमः जातिरुद्रशिवा तनूरघोरा पापकाशिनी तया नसन्वासन्तं या गिरिशन्ता विचाकशीः स्वाहा। ओम त्रातारमिन्द्रममितारमिन्द्रगुं हवि हविषु हवगुं सुरमिन्द्रम भयामि शुक्रं पुरहोतगुं स्वस्ति नो मघवाधात्विन्द्रः। ओम भूर्भुवस्वः इन्द्राय नमः स्वाहा। ओम सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रपाद शभूमिगुं सर्वत्यस्पित्वा त्यतिष्ठदशाङ्गुलं मा स्वाहा। पुरुष एवेदगुं सर्वञ्जतभूतं च भाव्यं मा उत्तामृतत्वस्य सानुजधन्येनातिरोहति स्वाहा। एतावानस्य महिमातो जायस्य पुरुषा पादुष्य विश्वभूतानि त्रिपादस्यामृतं देवी स्वाहा। त्रिपादूर्ध्वदत्पुरुषा ओम हरि ओम विष्णु विष्णु विष्णु। पूर्वोच्चारित संकल्पः अद्य समये भगवान कल्पेश्वर महादेव चरणारविंदेषु कामदेव चरणारविंदेषु रतिमय्या चरणारविंदेषु भगवान रुद्रदेवताः चरणारविंदेषु मम यजमानस्य सक्षम गोत्रोत्पन्ना शिवसतीश जगतापजी मिष्ठानं समर्पयामि। रामास्वामी गणेश नरसिंहाजी मिष्ठानं समर्पयामि, वस्त्रं समर्पयामि। थोटा मोहन कुमार जी थीगा गोत्रोत्पन्ना पीतवस्त्रं समर्पयामि। शुभांगिनी रणजित अमृताजी विष्णु गोत्रोत्पन्नः मिष्ठानं समर्पयामि। देवांजन देवजी भरद्वाज गोत्रोत्पन्नः मिष्ठानं वस्त्रं समर्पयामि। वस्त्रं समर्पयामि। हेमांग वेदिदी मधुवच्छक गोत्रोत्पन्नः पीतवस्त्रं समर्पयामि। तस्मिता दास गुप्ताजी मुदगल्या गोत्रोत्पन्नः मिष्ठानं समर्पयामि। तस्मिता दास गुप्ता मुदगल्या गोत्रोत्पन्ना मिष्ठानं समर्पयामि। आशुतोष कट्याल कश्यप गोत्रोत्पन्नः पीतवस्त्रं समर्पयामि। भार्गव शाह अंबाजी गोत्रोत्पन्नः मिष्ठानं वस्त्रं समर्पयामि। वस्त्रं समर्पयामि। रुकिए। पूर्णेन्दुदत्ता शाण्डिल्यगोत्रोत्पन्ना मिष्ठानं समर्पयामि। नीरव हरीश कुमार दवे पौनाश गोत्रोत्पन्ना पीतवस्त्रं समर्पयामि। श्री हरि सदाशिवे देशपांडे भरद्वाज गोत्रोत्पन्ना पीतवस्त्रं समर्पयामि। शोभित राजजी कश्यप गोत्रोत्पन्ना मिष्ठानं समर्पयामि। आर्यन त्यागी भरद्वाज गोत्रोत्पन्ना पीतवस्त्रं समर्पयामि। सौम्या त्रिवेदी उपमन्यु गोत्रोत्पन्ना मिष्ठानं समर्पयामि। रोहित दीपक मध्यांजी कश्यप गोत्रोत्पन्ना मिष्ठानं पीतवस्त्रं समर्पयामि। मनीष धनेश्वर कौंडिल्य गोत्रोत्पन्ना पीतवस्त्रं समर्पयामि। दिव्यानी जोशी शांडिल्य गोत्रोत्पन्ना मिष्ठानं समर्पयामि। ज्योति प्रसाद पात्रा जी बत्सल्यास्य गोत्रोत्पन्नः चंदनं समर्पयामि। सुदीप्ता घोष जी अलीमन गोत्रोत्पन्ना चंदनं समर्पयामि। शैफाली जी अठवासिया गोत्रोत्पन्ना चंदनं लालवस्त्रं पुष्पकेसरं समर्पयामि। चंदनं लालवस्त्रं पुष्पं केसरं समर्पयामि। फ्रांस विक्टोरिया कष्टोरिया कश्यप गोत्रोत्पन्ना केसरं समर्पयामि। अमित थपलू कश्यप गोत्रोत्पन्ना चंदनं समर्पयामि। इरुकुल्ला शिवप्रसाद गुप्ता पदिघेशिला गोत्रोत्पन्ना चंदनं समर्पयामि। रामास्वामी गणेश नरसिम्हा आत गोत्रोत्पन्ना चंदनं समर्पयामि, केसरं समर्पयामि। दीपक कुमार कौशल गोत्रोत्पन्ना केसरं समर्पयामि। सत्यमंगल कमलाकर रेगे कौशिक गोत्रोत्पन्ना चंदनं समर्पयामि। मनीष कुमार मीना टाटू गोत्रोत्पन्ना चंदनं समर्पयामि। मनीषा दास कश्यप गोत्रोत्पन्ना चंदनं समर्पयामि। अर्नावी बेज शांडिल्य गोत्रोत्पन्ना चंदनं समर्पयामि। ठोटा मोहन कुमार थीगा गोत्रोत्पन्ना चंदनं समर्पयामि। मनीषा दास काश्यप गोत्रोत्पन्ना केसर जलं समर्पयामि। किशोर कुणाल कश्यप गोत्रोत्पन्ना चंदनं समर्पयामि। विलासिनी देवी दास कश्यप गोत्रोत्पन्ना चंदनं समर्पयामि। हरीश कुमार चंदेश्वरा गोत्रोत्पन्ना चंदनं समर्पयामि, केसरं समर्पयामि। ऋषिकेश अभय मालंगावकर कश्यप गोत्रोत्पन्ना केसर समर्पयामि। भारती YM people ऋषि गोत्रोत्पन्ना चंदन केसर समर्पयामि। दिनेश कुमार गुप्ता मंडिका गोत्रोत्पन्ना चंदनं समर्पयामि। आशा गुप्ता गोयल गोत्रोत्पन्ना चंदनं समर्पयामि। तस्मिता दास गुप्ता मुदगल्या गोत्रोत्पन्ना केसरं समर्पयामि। दिनेश सिंह चौहान वशिष्ठ गोत्रोत्पन्ना चंदनं केसरं समर्पयामि। सुश्री शिल्पा साम प्रसाद उपमन्यु गोत्रोत्पन्ना चंदनं समर्पयामि, केसरं समर्पयामि। राजीव शैन गुप्ता शक्ति गोत्रोत्पन्ना केसरं समर्पयामि। आशुतोष कठियाल कश्यप गोत्रोत्पन्ना चंदनं पुष्पं केसरं समर्पयामि। भार्गव शाह अंबाजी गोत्रोत्पन्ना चंदनं पुष्पं केसरं समर्पयामि। पूर्णेन्दु दत्ता शांडिल्य गोत्रोत्पन्ना चंदनं केसरं समर्पयामि। नीरव हरीश कुमार दवे पौनाश गोत्रोत्पन्ना चंदनं केसरं समर्पयामि। चंदर सिंह कश्यप गोत्रोत्पन्ना चंदनं समर्पयामि। दिवाकर के कंचेला गोत्र पूर्वा भद्रपद नक्षत्र चंदनं समर्पयामि। चंदन राय कश्यप गोत्रोत्पन्ना चंदनं समर्पयामि। श्री हरि सदाशिव देशपांडे भरद्वाज गोत्रोत्पन्ना चंदनं समर्पयामि, पुष्पं समर्पयामि, केसरं समर्पयामि। आर्यन त्यागी भरद्वाज गोत्रोत्पन्ना चंदनं समर्पयामि, केसरजलं समर्पयामि। निश्चय आनंद सुमति गोत्रोत्पन्ना चंदनं समर्पयामि। कलवजीत सिंह हुंडल खाश्यप गोत्रोत्पन्ना चन्दनं समर्पयामि, केसरं समर्पयामि। सौम्या त्रिवेदी उपमन्यु पुष्पं समर्पयामि, केसरं समर्पयामि। अनमोल संजीव कश्यप गोत्रोत्पन्ना केसरं समर्पयामि। क्रीना हेमराजानी कश्यप गोत्रोत्पन्ना केसर चन्दनं समर्पयामि। रोहिता दीपक मध्याह्न कश्यप गोत्रोत्पन्ना चन्दनं पुष्पं केसरं समर्पयामि। रोहित दीपक मध्याह्न कश्यप गोत्रोत्पन्ना चन्दनं समर्पयामि, पुष्पं समर्पयामि, केसरं समर्पयामि। राजीव कुमार कश्यप वृषि गोत्रोत्पन्ना।